अथ दशमोऽध्यायः। अगस्त्य उवाच निराहारो नरो भूत्वा क्षीराहारोऽपि वा पुनः अजितं पूजयेद्विप्र तस्य सिद्धिः करे स्थिता। महोत्सवस्तु कर्तव्यो गीतवादित्र संयुतः एवं यः कुरुते धीमान् सर्वान् कामान् अवाप्नुयात्। एतस्मादुत्तरे विद्वन् वीरस्य शुभसूचकं स्थानं मत्तगजेन्द्रस्य वर्तते नियतव्रत। तदग्रे सरसि स्नात्वा वसेत् तत्र सुनिश्चितं पूर्णां सिद्धिमवाप्नोति यामवाप्य न शोचति। अयोध्यारक्षको वीरः सर्वकामार्थसिद्धिदः नवरात्रिषु पञ्चम्यां यात्रा संवत्सरी भवेत्। गन्धपुष्पादिधूपादि नैवेद्यादिविधानतः पूजनीयः प्रयत्नेन सर्वकामार्थसिद्धिदः। यं यं काममिहेच्छेत तं तं काममवाप्नुयात्। एतस्मात् दक्षिणे भागे सुरसा नाम राक्षसी विष्णुभक्ता सदा विप्र वर्तते सिद्धिदायिका। तां सम्पूज्य नरो भक्त्या सर्वान् कामान् अवाप्नुयात्। लङ्कास्थानादिहानीता रामेणोत्कृष्टकर्मणा अयोध्यायां स्थापिता सा रक्षार्थं नियतव्रतैः। सम्पूज्य विधिवत् तस्याः दर्शनं कार्यमादरात्। सर्वकामार्थसिद्ध्यर्थम् उत्सवोऽपि शुभप्रदः कर्तव्यः सुप्रयत्नेन गीतवादित्रसंयुतैः। नवरात्रे तृतीयायां यात्रा संवत्सरी भवेत्। सर्वदा सुखसन्तानसिद्धये परमार्थदा नानासङ्गीतवादित्र नृत्योत्सवमनोहरा। एवं कृतेन सन्देहः सर्वदा रक्षितो भवेत्। एतत् पश्चिमदिग्भागे वर्तते परमो मुने पिण्डारक इति ख्यातो वीरः परमपौरुषः पूजनीयः प्रयत्नेन गन्धपुष्पाक्षतादिभिः। यस्य पूजावशान् नृणां सिद्धयः करसंश्रिताः तस्य पूजाविधानेन कर्तव्यं पूजनं नरैः। सरयूसलिले स्नात्वा पिण्डारकं च पूजयेत्। पापिनां मोहकर्तारं मतिदं कृतिनां सदा तस्य यात्रा विधातव्या सपुष्या नवरात्रिषु। तत्पश्चिमदिशा भागे विघ्नेशं किल पूजयेत्। यस्य दर्शनतो नृणां विघ्नलेशो न विद्यते तस्माद् विघ्नेश्वरः पूज्यः सर्वकामफलप्रदः। तस्मात् स्थानत ऐशान्ये रामजन्म प्रवर्तते। जन्मस्थानमिदं प्रोक्तं मोक्षादिफलसाधनं। विघ्नेश्वरात् पूर्वभागे वसिष्ठादुत्तरे तथा लोमशात् पश्चिमे भागे जन्मस्थानं ततः स्मृतं। यदृष्ट्वा च मनुष्यस्य गर्भवासजयो भवेत् विना दानेन तपसा विना तीर्थैर्विना मखैः। नवमी दिवसे प्राप्ते व्रतधारी हि मानवः स्नानदानप्रभावेन मुच्यते जन्मबन्धनात्। कपिलाघो सहस्राणि यो ददाति दिने दिने तत्फलं समवाप्नोति जन्मभूमेः प्रदर्शनात्। आश्रमे वसतां पुंसां तापसानां च यत्फलं राजसूयसहस्राणि प्रतिवर्ष अग्निहोत्रतः। नियमस्थं नरं दृष्ट्वा जन्मस्थाने विशेषतः मातापित्रोर्गुरूणां च भक्तिमुद्वहतां सतां तत्फलं समवाप्नोति जन्मभूमेः प्रदर्शनात्। अथ सरयूवर्णनम्। पितॄणामक्षया तृप्तिः गया श्राद्धादिकं फलं मन्वन्तरसहस्रैस्तु काशीवासेषु यत्फलं तत्फलं समवाप्नोति
सरयूदर्शने कृते गयाश्राद्धं च ये कृत्वा पुरुषोत्तमदर्शनं कुर्वन्ति तत्फलं प्रोक्तं कलौ दाशरथीं पुरीं मथुरायां कल्पमेकं वसते मानवो यदि तत्फलं समवाप्नोति सरयूदर्शने कृते पुष्करेषु प्रयागेषु माघे वा कार्तिके तथा तत्फलं समवाप्नोति सरयूदर्शने कृते कल्पकोटिसहस्राणि ह्यवन्ति वासतो हि यत् तत्फलं समवाप्नोति सरयूदर्शने कृते षष्टिवर्षसहस्राणि भागीरथ्यावगाहनं तत्फलं निमिषार्धेन कलौ दाशरथीं पुरीं निमिषं निमिषार्धं वा प्राणिनां रामचिन्तनं संसारकारणाज्ञान नाशकं जायते ध्रुवं यत्र यत्र स्थितो यस्तु ह्ययोध्यां मनसा स्मरेत् न तस्य पुनरावृत्तिः कल्पान्तरशतैरपि जलरूपेण ब्रह्मैव सरयूर्मोक्षदा सदा नैवात्र कर्मणो भोगो रामरूपो भवेन्नरः पशुपक्षिमृगाश्चैव ये चान्ये पापयोनयः तेऽपि मुक्ता दिवं यान्ति श्रीरामवचनं यथा इत्युक्त्वा विरते तस्मिन् मुनौ कलशजन्मनि कृष्णद्वैपायनव्यासः पुनरूचे तपोधनः दुर्लभा सर्वजन्तूनां कथा विस्तरतः क्रमात् यात्राक्रमोऽपि च मया श्रुत आगच्छतां नृणाम् इदानीं श्रोतुमिच्छामि क्षेत्रस्थानां यथाविधि यात्राक्रमं मुनिश्रेष्ठ सम्यक् तत्तस्तपोधन फलं ब्रूहि क्रमेणैव विस्तरात् पृच्छतो मम यद्यस्ति मयि ते विद्वन् कृपा कारुणिकोत्तम यथा श्रुत्वा क्रमेणैव यात्रां विश्वविदां वरः करोमि त्वत्प्रसादेन तथा कुरु यतव्रत अगस्त्य उवाच शृणु वक्ष्यामि तत्त्वेन यात्राक्रममतादितः अयोध्यां सप्ततीर्थानां यथावत् अनुपूर्वशः मनोवाक्कायशुद्धेन निर्दोषेणान्तरात्मना मानसेषु सुतीर्थेषु स्नात्वा किल जितेन्द्रियः यः करोति विधिं सम्यक् स तीर्थफलमश्नुते व्यास उवाच मानसान्येव तीर्थानि कथयस्व तपोधन येषु स्नानवतां नृणां विशुद्धिर्मनसो भवेत् अगस्त्य उवाच शृणु तीर्थानि गदतो मानसानि ममानघ येषु सम्यक् नरः स्नात्वा प्रयाति परमां गतिम् सत्यतीर्थं क्षमातीर्थं तीर्थमिन्द्रियनिग्रहः सर्वभूतदयातीर्थं तीर्थानां सत्यवादिता ज्ञानतीर्थं तपस्तीर्थं कथितं तीर्थसप्तकं सर्वभूतदयातीर्थं विशुद्धिर्मनसो भवेत् यथा शरीरस्योद्देशाः केचिन्मध्योत्तमा स्मृताः तथा पृथिव्यामुद्देशाः केचित् पुण्यतमा स्मृताः तस्माद् भौमेषु तीर्थेषु मानसेषु च संवसेत् उभयेषु च यः स्नाति स याति परमां गतिम् तस्मात् त्वमपि विप्रेन्द्र विशुद्धेनान्तरात्मना यात्रां कुरु प्रयत्नेन यात्रा वै नोदिता मया तं तु वक्ष्यामि विप्रेन्द्र तीर्थयात्रा विधिं क्रमात् जायन्ते च जलेष्वेव म्रियन्ते च जलौकसः न च गच्छन्ति ते स्वर्गम् अशुद्धमनसो मलाः विषयेष्वनिशं रागो मनसो मल उच्यते तेष्वेव हि न संगम्य नैर्मल्यं समुदाहृतम्।
चित्तमन्तर्गतं दुष्टं तीर्थस्नानं न शुध्यति शतशोऽपि जलैर्धौते सुराभाण्डम् अपावनम् दानमिज्या तपश्शौचं तीर्थसेवा श्रुतिस्तथा सर्वाण्येतानि तीर्थानि यदि भावेन निर्मलः सर्वाण्येतानि तीर्थानि यदि भावेन निर्मलः निगृहीतेन्द्रियग्रामो यत्रैव वसते नरः तत्र तस्य कुरुक्षेत्रं नैमिषं पुष्करं तथा एतत्ते कथितं विप्र मानसं तीर्थलक्षणं स्नाते यस्मिन् क्रियाः सर्वाः सफला स्युः क्रियावतां प्रातरुत्थाय मतिमान् संगमे स्नानमाचरेत् विभुं विष्णुहरिं दृष्ट्वा स्नायाद्वै ब्रह्मकुण्डके चक्रतीर्थे नरस्नात्वा दृष्ट्वा चक्रहरिं विभुं ततो धर्महरिं दृष्ट्वा सर्वपापैः प्रमुच्यते एकादश्याम् इयं यात्रा शुभावः प्रातरुत्थाय मतिमान् स्वर्गद्वारजलप्लुतः विधाय नित्यजं कर्म अयोध्यां च विलोकयेत् सरयूं तु ततो दृष्ट्वा पश्यन् मत्तगजं ततः बन्दीं च शीतलां चैव बटुकं च विलोकयेत् तदग्रसरसि स्नात्वा महाविद्यां विलोकयेत् पिण्डारकं ततो दृष्ट्वा ततो भैरवदर्शनम् अष्टम्यां च चतुर्दश्यां एषा यात्रा फलप्रदा अंगारकचतुर्थ्यां तु पूर्वोक्ता देवता अपि विघ्नेशं च ततः पश्येत् सर्वकामार्थसिद्धये प्रातरुत्थाय मतिमान् ब्रह्मकुण्डजले प्लुतः विष्णुं विष्णुहरिं दृष्ट्वा मनोवाक्काय शुद्धिमान् मन्त्रेश्वरं ततो दृष्ट्वा महाविद्यां विलोकयेत् अयोध्यां च ततो दृष्ट्वा सर्वकामार्थसिद्धये स्वर्गद्वारे नरस्नात्वा सचैलो विजितेन्द्रियः नानाविधानि पापानि बहुजन्मकृतानि च सचैलस्नानतो यान्ति तस्मात् सचैलमाचरेत् एषा वै गतिता यात्रा सर्वपापहरा शुभा य एवं कुरुते यात्रां नित्यं शुभफलप्रदां न तस्य पुनरावृत्तिः कल्पकोटिशतैरपि तस्मात् त्वमपि विप्रेन्द्र अयोध्यां व्रज माचिरं तत्र गत्वा क्रमेणैव यात्रां कुरु यतेन्द्रियः अयोध्या परमं स्थानम् अयोध्या परमं महत् अयोध्यायाः समा काचित् पुरी नैव प्रदृश्यते अयोध्या परमं स्थानं विष्णुचक्रे प्रतिष्ठितम् इत्येतत् कथितं विप्र मया पृष्टं हि यत्त्वया समाश्रयमुने तां त्वम् अनुजानाहि मामतः सूत उवाच इत्येतदुक्त्वा विरते मुनौ कलशजन्मनि उवाच मधुरं वाक्यं व्यासः स तपसां निधिः व्यास उवाच धन्योऽस्मि अनुगृहीतोऽस्मि कृतकृत्योऽस्म्यहं मुने सत्यं शौचं श्रुतं विप्रं सुशीलं च क्षमार्जवं सर्वं च निष्फलं तस्य अयोध्यां नागतो यदि यस्मिन्मयि प्रसन्नेन त्वयोक्तो धर्मनिर्णयः इदानीमपि गच्छामि ह्ययोध्यां निर्मलां पुरीं त्वमपि व्रज विप्रेन्द्र स्वमाश्रमपदं निजं सूत उवाच इत्येवमुक्त्वा क्रमशो यात्राविधिमनुत्तमं जगाम तपसां राशिः अगस्त्यः कुम्भसम्भवः स्वम् आश्रमपदं धीरो विस्मयोत्पुल्ललोचनः व्यासोऽपि महसां राशिः जगाम विजितेन्द्रियः अयोध्यामागतो विप्रः सर्वकामार्थसिद्धये आगत्यैतद्विधानेन कृत्वा यात्रां यथाक्रमं दृष्ट्वा
महाश्चर्यकरं कारणं तीर्थमुत्तमम् आनन्दतुन्दिलस्तत्र सम्यगाचम्य बुद्धिमान् ततो जगाम विप्रेन्द्रः स्वम् आश्रमपदं मुनिः व्यासेन कथितं मह्यं माहात्म्यं क्रमशस्तदा मया श्रुत्वा तु माहात्म्यं यात्रां कृत्वा विधानतः कुरुक्षेत्रे समागत्य भवदग्रे निरूपितम् इदं माहात्म्यमतुलं यः पठेत् प्रयतो नरः श्रद्धया यश्च शृणुयात् स याति परमां गतिम् तस्मादेतत् प्रयत्नेन श्रोतव्यं च जनैः सदा द्विजपूजा विष्णुपूजा विधातव्या प्रयत्नतः दातव्यं च सुवर्णादि यथाशक्त्या द्विजन्मने पुत्रार्थी लभते पुत्रान् धर्मार्थी धर्ममाप्नुयात् अतिविपुलविधानैर्वर्णितं धर्म्यमाद्यं कलयति परभक्त्या क्षेत्रमाहात्म्यमेतत् य इह मनुजवर्यः श्रीसनातः स सम्यक् व्रजति हरिनिवासं सर्वभोगांश्च भुक्त्वा यः पाठकस्यापि कदाचिदेव ददाति वित्तं च यथात्मशक्त्या पात्राणि वस्त्राणि मनोहराणि रौप्यं सुवर्णं च गवीः समुच्येत् इति श्रीस्कान्दे महापुराणे 81 संहितायां द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्ये अगस्त्यव्याससंवादे अयोध्यायात्राविधिक्रमवर्णनं नाम 10मोऽध्यायः। इति श्रीस्कान्दे महापुराणे द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्यं सम्पूर्णम्।